नित्यादौ वेदविदोऽयं प्रवदन्ति ब्रह्माद्यायं लोकविधाने प्रणमन्ति योऽन्तर्यामी प्राणिगणानां हृदयस्थः तं विघ्नेशं दुःखविनाशं कलयामि। गंगा गौरी शंकर संतोषकवृत्तं गंधर्वाली गीतचरित्रं सुपवित्रम् यो देवानामादिरनादिर्जगदीशं तं विघ्नेशं दुःखविनाशं कलयामि। गच्छेत् सिद्धिं यन्मनुजापि कार्याणां गन्तापारं संस्कृतिसिन्धुर्यद्वेत्ता गर्भग्रन्थेर्यः किल वेत्ता गणराजः तं विघ्नेशं दुःखविनाशं कलयामि। तन्यै तुच्चैर्वर्णजपादौ पूजार्थं यद्यन्त्रान्तः पश्चिमकोणे निर्दिष्टम् बीजं जातु पुष्टिदमाध्वरणवाक्यैः तं विघ्नेशं दुःखविनाशं कलयामि। पद्भ्यां पद्मश्रीमद्महृद्भां प्रत्यूषे मूलाधारं गोरुहभास्वद्भानुभ्याम् योगी यस्य प्रत्यहमजपार्पणदक्षः तं विघ्नेशं दुःखविनाशं कलयामि। त्वत्त्वं यस्य श्रुतिगुरुवाक्यैरधिगत्य ज्ञानी प्रारब्धानुभावन्ते निजधामा शान्ता विद्या तत्कृतबोधस्वयमीयात् तं विघ्नेशं दुःखविनाशं कलयामि। तत्त्वं यस्य श्रुतिगुरुवाक्यैरधिगत्य ज्ञानी प्रारब्धानुभावन्ते निजधामा शान्ता विद्या तत्कृतबोधस्वयमीयात् तं विघ्नेशं दुःखविनाशं कलयामि। ये ये भोगा लोकहितार्था सपुमार्थाः ये ये योगाः साध्यसुलोकाः सुकृतार्थाः ते सर्वे सूर्यन्मनु जपतः पुरुषाणां तं विघ्नेशं दुःखविनाशं कलयामि। ये ये योगाः साध्यसुलोकाः सुकृतार्थाः ते सर्वे सूर्यन्मनुजपतः पुरुषाणां तं विघ्नेशं दुःखविनाशं कलयामि। नत्वा नित्यं यस्य पदाब्जं मुहुरद्धि निर्द्वैतात्मा खण्डसुखास्यादत्तमोहः कामान् प्राप्नोतीति किमाश्चर्यमिदानीं तं विघ्नेशं दुःखविनाशं कलयामि। मस्तप्रोज्यच्चन्द्रकिशोरं करवक्त्रं पुस्ताक्षस्रक्पाशश्रुणिस्फीतकराब्जम् शूर्पस्रोतं सुन्दरगात्रं शिवपुत्रं तं विघ्नेशं दुःखविनाशं कलयामि। सिद्धान्तार्थं सिद्धिगणेशस्तुतिमेनां
सुब्रह्मण्याह्वयसूर्यक्तां मनुयुक्ताम् उक्त्वा श्रुत्वापेक्षितकार्यं निर्विघ्नं मुक्त्वा मोहं बोधमुवेयात् तद्भक्तिः उक्त्वा श्रुत्वापेक्षितकार्यं निर्विघ्नं मुक्त्वा मोहं बोधमुवेयात् तद्भक्तिः तद्भक्तिः तद्भक्तिः। ओमित्यादौ वेदविदोऽयं प्रवदन्ति ब्रह्माध्यायं लोकविधाने प्रणमन्ति योऽन्तर्यामी प्राणिगणानां हृदयस्थः तं विघ्नेशं दुःखविनाशं कलयामि। गंगा गौरी शंकर संतोषकवृत्तं गन्धर्वाली गीतचरित्रं सुपवित्रम् यो देवानामादिरनादिर्जगदीशं तं विघ्नेशं दुःखविनाशं कलयामि। गच्छेत् सिद्धिं यन्मनुजापि कार्याणां गन्तापारं संस्कृतिसिन्धुर्यद्वेत्ता गर्भग्रन्थेर्यः किल वेत्ता गणराजः तं विघ्नेशं दुःखविनाशं कलयामि। तन्यै तुच्चैर्वर्णजपादौ पूजार्थं यद्यन्त्रान्तः पश्चिमकोणे निर्दिष्टम् बीजं जातु पुष्टिदमाध्वरणवाक्यैः तं विघ्नेशं दुःखविनाशं कलयामि। पद्भ्यां पद्मश्रीमद्महृद्भां प्रत्यूषे मूलाधारं गोरुहभास्वद्भानुभ्याम् योगी यस्य प्रत्यहमजपार्पणदक्षः तं विघ्नेशं दुःखविनाशं कलयामि। त्वत्त्वं यस्य श्रुतिगुरुवाक्यैरधिगत्य ज्ञानी प्रारब्धानुभावन्ते निजधामा शान्ता विद्या तत्कृतबोध स्वयमीयात् तं विघ्नेशं दुःखविनाशं कलयामि। तत्त्वं यस्य श्रुतिगुरुवाक्यैरधिगत्य ज्ञानी प्रारब्धानुभावन्ते निजधामा शान्ता विद्या तत्कृतबोध स्वयमीयात् तं विघ्नेशं दुःखविनाशं कलयामि। ये ये भोगा लोकहितार्था सपुमार्थाः ये ये योगाः साध्यसुलोकाः सुकृतार्थाः ते सर्वे सूर्यन्मनु जपतः पुरुषाणां तं विघ्नेशं दुःखविनाशं कलयामि। ये ये योगाः साध्यसुलोकाः सुकृतार्थाः ते सर्वे शूर्यन्मनुजपतः पुरुषाणां तं विघ्नेशं दुःखविनाशं कलयामि। नत्वा नित्यं यस्य पदाब्जं मुहुरर्ति निर्द्वैतात्मा खण्डसुखा स्यादत्तमोहः
कामान् प्राप्नोतीति किमाश्चर्यमिदानीं तं विघ्नेशं दुःखविनाशं कलयामि मस्तप्रोज्यच्चन्द्रकिशोरं करवक्त्रं पुस्ताक्षस्रक्पाशश्रुणिस्फीतकराब्जम् शूर्पस्रोतं सुन्दरगात्रं शिवपुत्रं तं विघ्नेशं दुःखविनाशं कलयामि सिद्धान्तार्थं सिद्धिगणेशस्तुतिमेनां सुब्रह्मण्याह्वयसूर्यक्तां मनुयुक्ताम् उक्त्वा श्रुत्वापेक्षितकार्यं निर्विघ्नं मुक्त्वा मोहं बोधमुवेयात् तद्भक्तिः उक्त्वा श्रुत्वापेक्षितकार्यं निर्विघ्नं मुक्त्वा मोहं बोधमुवेयात् तद्भक्तिः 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 ओमिच्छादौ वेदविदोऽयं प्रवदन्ति ब्रह्माध्यायं लोकविधाने प्रणमन्ति योऽन्तर्यामी प्राणिगणानां हृदयस्थः तं विघ्नेशं दुःखविनाशं कलयामि गंगा गौरी शंकर संतोषकवृत्तं गन्धर्वाली गीतचरित्रं सुपवित्रम् यो देवानामादिरनादिर्जगदीशं तं विघ्नेशं दुःखविनाशं कलयामि गच्छेत् सिद्धिं यन्मनुजापि कार्याणां गन्तापारं संस्कृतिसिन्धुर्यद्वेत्ता गर्भग्रन्थेर्यः किल वेत्ता गणराजः तं विघ्नेशं दुःखविनाशं कलयामि तन्यै तुच्चैर्वर्णजपादौ पूजार्थं यद्यन्त्रान्तः पश्चिमकोणे निर्दिष्टम् बीजं जातु पुष्टिदमाध्वरणवाक्यैः तं विघ्नेशं दुःखविनाशं कलयामि पद्भ्यां पद्मश्रीमद्महृद्भां प्रत्यूषे मूलाधारं गोरुहभास्वद्भानुभ्याम् योगी यस्य प्रत्यहमजपार्पणदक्षः तं विघ्नेशं दुःखविनाशं कलयामि त्वत्त्वं यस्य श्रुतिगुरुवाक्यैरधिगत्य ज्ञानी प्रारब्धानुभावन्ते निजधामा शान्ता विद्या तत्कृतबोधस्वयमीयात् तं विघ्नेशं दुःखविनाशं कलयामि तत्त्वं यस्य श्रुतिगुरुवाक्यैरधिगत्य ज्ञानी प्रारब्धानुभावन्ते निजधामा शान्ता विद्या तत्कृतबोधस्वयमीयात् तं विघ्नेशं दुःखविनाशं कलयामि ये ये भोगा लोकहितार्था सपुमार्थाः ये ये योगाः साध्यसुलोकाः सुकृतार्थाः
ते सर्ये सूर्यन्मनु जपतः पुरुषाणां तं विघ्नेशं दुःखविनाशं कलयामि। ये ये योगाः साध्यसुलोकाः सुकृतार्थाः ते सर्वे शृण्वन्मनुजपतः पुरुषाणां तं विघ्नेशं दुःखविनाशं कलयामि। नत्वा नित्यं यस्य पदाब्जं मुहुरर्ति निर्द्वैतात्मा खण्डसुखा स्यादत्तमोहः कामान् प्राप्नोतीति किमाश्चर्यमिदानीं तं विघ्नेशं दुःखविनाशं कलयामि। मस्तप्रोज्यच्चन्द्रकिशोरं करवक्त्रं पुस्ताक्षस्रक्पाशश्रुणिस्फीतकराब्जम् शूर्पस्रोतं सुन्दरगात्रं शिवपुत्रं तं विघ्नेशं दुःखविनाशं कलयामि। सिद्धान्तार्थं सिद्धिगणेशस्तुतिमेनां सुब्रह्मण्याह्वयसूर्यक्तां मनुयुक्ताम् उक्त्वा श्रुत्वापेक्षितकार्यं निर्विघ्नं मुक्त्वा मोहं बोधमुवेयात् तद्भक्तिः। उक्त्वा श्रुत्वापेक्षितकार्यं निर्विघ्नं मुक्त्वा मोहं बोधमुवेयात् तद्भक्तिः तद्भक्तिः तद्भक्तिः। ओमिच्छादौ वेदविदोऽयं प्रवदन्ति ब्रह्माध्यायं लोकविधाने प्रणमन्ति योऽन्तर्यामी प्राणिगणानां हृदयस्थः तं विघ्नेशं दुःखविनाशं कलयामि। गंगा गौरी शंकर संतोषकवृत्तं गन्धर्वाली गीतचरित्रं सुपवित्रम् यो देवानामादिरनादिर्जगदीशं तं विघ्नेशं दुःखविनाशं कलयामि। गच्छेत् सिद्धिं यन्मनुजापि कार्याणां गन्तापारं संस्कृतिसिन्धुर्यद्वेत्ता गर्भग्रन्थेर्यः किल वेत्ता गणराजः तं विघ्नेशं दुःखविनाशं कलयामि। तन्यै तुच्चैर्वर्णजपादौ पूजार्थं यद्यन्त्रान्तः पश्चिमकोणे निर्दिष्टम् बीजं जातु पुष्टिदमाध्वरणवाक्यैः तं विघ्नेशं दुःखविनाशं कलयामि। पद्भ्यां पद्मश्रीमद्महृद्भां प्रत्यूषे मूलाधारं गोरुखभास्वद्भानुभ्याम् योगी यस्य प्रत्यहमजपार्पणदक्षः तं विघ्नेशं दुःखविनाशं कलयामि। त्वत्त्वं यस्य श्रुतिगुरुवाक्यैरधिगत्य ज्ञानी प्रारब्धानुभावन्ते निजधामा शान्ता विद्या तत्कृतबोध स्वयमीयात्
तं विघ्नेशं दुःखविनाशं कलयामि। तत्त्वं यस्य श्रुतिगुरुवाक्यैरधिगत्य ज्ञानी प्रारब्धानुभावन्ते निजधाम। शान्ता विद्या तत्कृतबोधः स्वयमीयात् तं विघ्नेशं दुःखविनाशं कलयामि। ये ये भोगा लोकहितार्था सपुमार्थाः ये ये योगाः साध्यसुलोकाः सुकृतार्थाः ते सर्वे सूर्यन्मनु जपतः पुरुषाणां तं विघ्नेशं दुःखविनाशं कलयामि। ये ये योगाः साध्यसुलोकाः सुकृतार्थाः ते सर्वे श्रूयन्मनुजपतः पुरुषाणां तं विघ्नेशं दुःखविनाशं कलयामि। नत्वा नित्यं यस्य पदाब्जं मुहुरर्ति निर्द्वैतात्मा खण्डसुखा स्यादत्तमोहः। कामान् प्राप्नोतीति किमाश्चर्यमिदानीं तं विघ्नेशं दुःखविनाशं कलयामि। मस्तप्रोज्यच्चन्द्रकिशोरं करवक्त्रं पुष्टाक्षस्रक्पाश शृणिस्फीतकराब्जम् शूर्पस्रोतं सुन्दरगात्रं शिवपुत्रं तं विघ्नेशं दुःखविनाशं कलयामि। सिद्धान्तार्थं सिद्धिगणेशस्तुतिमेनां सुब्रह्मण्याह्वयसूर्यक्तां मनुयुक्ताम् उक्त्वा श्रुत्वापेक्षितकार्यं निर्विघ्नं मुक्त्वा मोहं बोधमुवेयात् तद्भक्तिः। उक्त्वा श्रुत्वापेक्षितकार्यं निर्विघ्नं मुक्त्वा मोहं बोधमुवेयात् तद्भक्तिः तद्भक्तिः तद्भक्तिः। इति श्री सुब्रह्मण्य योगी विरचिता श्री गणेश मंत्र प्रभाव स्तुति संपूर्णम्।